वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला कृते सर्वेभ्यः सर्वाभ्यः स्वागतं सुस्वागतं च व्याहरामि। इदं प्रथमं पत्रं विषयः भवति लघुशब्देन्दुशेखरस्य परिभाषा प्रकरणम्। अन्तिमा यं परिभाषा अकृतव्यूहाः पाणिनीयाः इति भवन्तः जानन्ति। लघुशब्देन्दुशेखर ग्रन्थस्य परिभाषा प्रकरणे पाणिनि विरचितानि परिभाषा सूत्राणि व्याख्यातानि। सूत्राणां व्याख्यानमेव अत्र विहितं, परन्तु अन्ते तिस्रः परिभाषाः नागेशेन आलोचिताः। यतोहि सिद्धान्तकौमुद्यां परिभाषा प्रकरणे परिभाषात्रयं दीक्षितेन उट्टङ्कितं। परनित्य अंतरंग अपवादानाम् उत्तरोत्तरं बलीयः असिद्धं बहिरंगमंतरंगे अकृतव्यूहाः पाणिनीयाः इति परिभाषात्रयं तत्र दीक्षितेन उल्लिखितम्। अतएव तिस्रः एताः परिभाषाः नागेशेन अत्र व्याख्याताः। अधुना अकृतव्यूहाः पाणिनीयाः इति परिभाषा विषये चर्चा करिष्यते। अस्य पाठ्यस्य मुख्यांशाः एवं भवन्ति। आदौ परिभाषायाः अर्थः पूर्वात् परं बलवत् परात् नित्यं बलवत् लीयः परात् अंतरंगं बलीयः परात् अपवादो बलीयः नित्यात् अंतरंग बलीयः अंतरंगात् अपवादो बलीयान्। आदौ परिभाषायाः अर्थः अकृतव्यूहा शब्दस्य निर्वचनं दीक्षितमते परिभाषायाः अर्थः कयटमतेन परिभाषायाः अर्थः परिभाषायाः ज्ञापकम् एवं नागेशमते परिभाषायाः खण्डनम् एते पाठ्यस्य मुख्यांशाः भवन्ति। प्रयोगसिद्धिरेव व्याकरणस्य प्रयोजनम्। अस्य प्रयोगस्य सिद्ध्यर्थं परिभाषायाः आवश्यकता व्याकरणे दृश्यते। साधुशब्दानां निष्पत्तये यत्र किमपि असौविध्यं परिलक्ष्यते तत्र परिभाषाम् आश्रयन्ति वैयाकरणाः। विद्यादिसूत्राणां प्रवृत्तौ अतिव्याप्ति अव्याप्ति असंभवादि दोषवारणाय परिभाषाणाम् आश्रयणं क्रियते। परिभाषाणाम् आश्रयणेन इष्टसाधनं भवति, न तु अनिष्टस्य प्रसक्तिः। परिभाषेन्दुशेखरे परिभाषायाः विभागत्रयं नागेशेन प्रदर्शितं। तज्जथा ज्ञापकसिद्धा परिभाषा, न्यायसिद्धा परिभाषा, वाचनिकी परिभाषा।
ज्ञापक सिद्धा परिभाषा मुख्यतः द्विविधा भवति। निर्देशानुपपत्ति ज्ञापक ज्ञापिता, अर्थानुपपत्ति ज्ञापक ज्ञापिता च। सूत्रस्य सूत्रांशस्य वा प्रतिपादितो अर्थः येन विना अनुपपन्नं भवति तदेव तस्य ज्ञापकम्। ज्ञापक ज्ञापितार्थेन तस्यार्थस्य संगतिर्भवति। कानिचित् सूत्राणि परिभाषां विना व्यर्थानि ते प्रतीयन्ते। सूत्रं व्यर्थीभूय सिद्ध प्रयोगं व्यर्थीभूय सूत्रोपात्तं पदं व्यर्थीभूय इमानि वचनानि उपायत्रयेण ज्ञापितानि। ज्ञापकस्य यत् लक्षणं स्वांशे चारितार्थ्यं वचन सिद्धि फलं चान्यत्र न्याय सिद्धा परिभाषा। न्याय शब्देन परिभाषा विषये लोक न्यायः इत्यर्थः निष्पन्नः। लोके शास्त्रे च प्रसिद्धवचनं न्यायः इति कथ्यते। यथा छिन्नपुच्छविशिष्टः स्वापदेन व्यवह्रियते न तु अस्वादिपदेन। अतः एकदेशविकृतम् अनन्यवत् इति लोकन्यायसिद्धा परिभाषा वर्तते। यदि कस्यचित् जनस्य कस्याः व्यक्तेः अथवा कस्यचित् पदार्थस्य एकदेशस्य विकृतिः भवति तर्हि सः तदेव प्रतीयते न अन्यथा प्रतीयते इति लोकन्यायं समाश्रित्य एकदेश विकृतम् अनन्यवत् इति परिभाषाकारैः स्वीकृता। इत्थं बहवः लोकन्यायाः सन्ति। लोकन्यायं समाश्रित्य पतञ्जलिना भाष्ये समाधानं प्रदत्तम्। तदनन्तरं वाचनिकी परिभाषा। याः परिभाषाः पाणिनि कात्यायन पतञ्जलिभिः साक्षात् कंठरवेण वचनरूपेण प्रतिपादिताः ताः भवन्ति वाचनिकी परिभाषा। अर्थात वचनेन प्रोक्ता या परिभाषा सा वाचनिकी भवति। वचनतया या परिभाषा सूत्रस्य व्याख्यान प्रसंगे सूत्रस्य व्याख्यान संदर्भे पठिता प्रतिपन्ना च विद्यते सा वाचनिकी परिभाषा भवति। व्याकरणशास्त्रे परिभाषाकाराणाम् ऐतिह्यं दरीदृश्यते। बहवः परिभाषाकाराः तेषां वैदुष्यं परिभाषामाध्यमेन प्रतिपादितवन्तः। परिभाषा विषये तेषां परिभाषाकाराणां मतभेदोऽपि दृश्यते। सर्वाः परिभाषाः सर्वे न स्वीकुर्वन्ति।
परिभाषायाः स्वरूपमपि भिन्नतया प्रतिपादयन्ति। परिभाषाणाम् अर्थमपि अन्यथा प्रतिपादयन्ति, निष्पादयन्ति, सम्पादयन्ति च। अकृतव्यूहाः पाणिनीयाः इति यं परिभाषा ब्याडी, शाकटायन, जैनेन्द्र, पुरुषोत्तमदेव, क्षीरदेव, नीलकंठ, हरिभास्कर, शेषाद्रि, भास्कर कृत परिभाषा सूचनादि ग्रंथेषु व्याख्याता दृश्यते। नागेश भट्टस्य परिभाषेन्दुशेखरे अकृतव्यूहाः पाणिनीयाः इति परिभाषायाः विषये मतत्रयं समुपलभ्यते। कयटेन, दीक्षितेन च परिभाषा इयं स्वीक्रियते, परन्तु परिभाषायाः अर्थः भिन्नतया प्रतिपादितः। नागेशः एनां परिभाषां नाङ्गीकरोति। भाष्येऽपि अस्याः परिभाषायाः उल्लेखः न कुत्रापि दृष्टः। अतः भाष्ये अनुक्तत्वात् यं परिभाषा नास्ति इति नागेशस्य अभिमतम्। अकृतव्यूहाः पाणिनीयाः इति परिभाषायाः अर्थः निरूप्यते। न कृतः व्यूहः यैः ते अकृतव्यूहाः। विशिष्टः ऊहः व्यूहः। ऊह शब्दस्य को अर्थः? ऊह नाम तर्कः अथवा निश्चयः अथवा शास्त्र प्रवृत्ति विषयः। यदि विशिष्टः ऊह व्यूहः तर्हि वैशिष्ट्यं किम् अस्ति? वैशिष्ट्यं च निमित्त विनाशेपि कार्यस्थिति रूपः अत्र वैशिष्ट्यम्। अत्र निमित्तपदेन किं गृह्यते? किं तावत् निमित्तम्? अत्र निमित्तपदेन निमित्तकारणम् उच्यते। पाणिनिना प्रोक्तं पाणिनीयम् तदधीते इति पाणिनीयाः पाणिनि शिष्याः। व्याकरण अध्येतारः निमित्त विनाश संभावनायां तन्निमित्त प्रयुक्तं कार्यं प्रागेव न कुर्वन्ति नोच्चारयन्ति इति अस्याः परिभाषायाः अर्थः। इयं परिभाषा दीक्षितेन अंगीकृता। परिभाषायाः अर्थः दीक्षितेन प्रतिपादितः। अधुना दीक्षितमतम् उपस्थाप्यते। निमित्तं विनाशोन्मुखं दृष्ट्वा तत्पर प्रयुक्तं कार्यं न कुर्वन्ति पाणिनीयाः इति दीक्षितेन प्रतिपादितम्। भावि निमित्त विनाशे इति अध्याहारः अत्र करणीयः। यतोहि अकृतव्यूहाः पाणिनीयाः अत्र परिभाषा स्वरूपे पदद्वयम् एव अस्ति। अकृतव्यूहाः इति एकं पदं, पाणिनीयः इति अपरं पदं। तर्हि कथम् अर्थप्रतिपादनावसरे दीक्षितेन प्रतिपादितं निमित्तं विनाश उन्मुखं दृष्ट्वा तत्प्रयुक्तं कार्यं न कुर्वन्ति पाणिनीयः इति
अतः भावी निमित्त विनाशे इति अध्याहारः करणीयः। अन्यथा पाणिनीयाः शास्त्र प्रवृत्तिं न कुर्वन्ति इत्येव अर्थः शब्द मर्यादया लभ्यते। तेन सर्वेषां शस्त्राणाम् अनया परिभाषया निषेधात् सकल शास्त्रस्य वैकल्यापत्तिः स्यात्। अतएव भावे निमित्त विनाशे इति पदस्य अध्याहारः विधेयः। अत्र व्यूहोपदेन कस्य ग्रहणं भवति इति जिज्ञासायाम् उच्यते। व्यूहोपदेन अंतरंगशास्त्रं गृह्यते। कुतः इति चेत् बहिरंग अपोहन रूपत्वात् अंतरंगशास्त्रमेव गृह्यते। बहिरंगेण शस्त्रेण निमित्त विनाश द्वारा अपोह्यते नाम दूरीक्रियते यत् तद्रूपत्वम् अंतरंगशास्त्रस्य। अत्र व्यूहन शब्दः वर्तते। बहिरंग अपोहन रूपत्वात् व्यूहन शब्दः कर्मल्युडन्तः अर्थात कर्मणि अर्थे ल्युट् प्रत्ययः विधीयते। व्यूह शब्दे तु कर्मणि अर्थे घञ् प्रत्ययः विहितः। अंतरंग शास्त्रं निमित्त विनाशं दृष्ट्वा पूर्वमपि न कुर्वन्ति इत्यर्थः निष्पन्नः। निमित्त विनाश संभावनायाम् इति अध्याहार लभ्यम्। भावी निमित्त विनाशे कार्यस्य अनुत्पत्तौ लोके दृष्टान्तः उपलभ्यते। यथा नद्याः जलवृद्धेः संभावनया पूर्वमेव भवन निर्माणादिकं तत्र न कुर्वन्ति जनाः। यदि नदी समीपे भवनस्य निर्माणं भवति अथवा तत्र कीदृशमपि कार्यं भवेत् तर्हि यदा वर्षाकाले नद्याः जलवृद्धि भवति तदा तेषां सर्वेषां कार्याणां विनाशो भविष्यति इति मनसि निधाय पूर्वमेव कार्यं जनाः न कुर्वन्ति। तथैव भावी निमित्त विनाशे कार्यस्य अनुत्पत्तिः शास्त्रेऽपि क्रियते इति नागेशस्य अभिप्रायः न इति तु दीक्षितस्य अभिप्रायः भवति। एतादृशः अर्थः दीक्षितेन प्रतिपादितः। दीक्षितस्य अस्याः परिभाषा विषये यः आशयः आसीत् तस्य आशयस्य व्याख्यानमेव नागेशेन प्रदत्तं, किन्तु स्वकीयं मतम् एतत् न भवति नागेशस्य। बहिरंगेण अंतरंगस्य निमित्त विनाशे पश्चात् संभाविते पूर्वम अंतरंगम न प्रवर्तते इति दीक्षितस्य सिद्धान्तः। यदि अकृत व्यूहाः पाणिनीयाः
इति परिभाषा अस्माभिः स्वीकरिष्यते तर्हि अस्याः परिभाषायाः किं फलम् अस्ति इति विविच्यते। सेदुषः इत्यत्र सेदवश इति अवस्थायां पूर्वोपस्थितिकत्वरूपस्य अंतरंगत्वात् आर्धधातुकस्य इड् बलादेः इति सूत्रेण इडागमो भवति। ततः वसोः संप्रसारणम् इति सूत्रेण संप्रसारणे कृतेपि तस्य इटः श्रवणं स्यात्। एवं च सेदुषः इति रूपं न सिद्ध्यति। अतः अकृतव्यूहाः पाणिनीयाः इति परिभाषां समाश्रित्य इति परिभाषाम् अंगीकृत्य सेदुषः इत्यस्य रूपसिद्धिं दीक्षितादयः वैयाकरणाः सम्पादयन्ति। सेद वश इति अवस्थायां बलादिरूपं शीघ्र उपस्थितिं निमित्तम् आदाय प्रवर्तमानेन वसोः संप्रसारणम् इति बहिरंगेन बलाधिस्थलक्षणस्य इटः निमित्तस्य विनाश संभावनायां पूर्वमेव इट् कार्यं न कुर्वन्ति पाणिनीयाः। अतः सेदुषः इति रूपं सिद्ध्यति। अस्याः परिभाषायाः ज्ञापक विषये चर्चा उपस्थाप्यते। इयं ज्ञापक सिद्धा परिभाषा भवति। समर्थानां प्रथमादवा इति सूत्रस्थं समर्थानाम् इति पदम् अस्याः परिभाषायाः ज्ञापकम्। समर्थानां प्रथमादवा इति सूत्रे दीक्षितेन उक्तं किं तावत् समर्थानां समर्थानां नाम कृतसन्धिकार्याणाम् इति दीक्षितेन प्रतिपादितम्। अतः कृतसन्धिकार्येभ्यः प्रत्युत्पत्तिनिमित्तं सूत्रे समर्थानाम् इति पदं प्रदत्तम्। समर्थानाम् इत्यस्य कृतसन्धिकार्याणाम् इति अर्थः प्रतिपादितः दीक्षितेन। यदि अकृतव्यूहा परिभाषा नास्ति, यदि यं परिभाषा अस्माभिः न स्वीक्रियते तर्हि शु युक्त उत्थित इत्यत्र अंतरंगत्वात् आदौ दीर्घकार्यं भवति। ततः यं प्रत्ययः एवं च सौत्थितः इति रूपं निष्पन्नं भवति। अतः समर्थानाम् इति ग्रहणं व्यर्थं भवति। समर्थग्रहणं व्यर्थीभूय अकृतव्यूहाः पाणिनीयाः इति परिभाषां ज्ञापयति। कयटमते परिभाषायाः अर्थः विवेच्यते। दीक्षितेन अस्याः परिभाषायाः यः अर्थः प्रतिपादितः कयटेन तो भिन्नतया अस्याः परिभाषायाः अर्थः प्रतिपादितः। कयटमते समर्थानाम् इति सूत्रे समर्थवचनेन यं परिभाषा ज्ञाप्यते। न कृतो विशिष्टः ऊहः नाम तर्कः
नाम निमित्त कारण विनाशेपि कार्यस्थिति रूपः यैः ते पाणिनीयाः इति अक्षरार्थः प्रतिपादितः। अत्र भावि निमित्त विनाशे इति पदस्य अध्याहारवत् निमित्त कारण विनाशेपि इत्यस्य अध्याहारो न विधेयः। निमित्त कारण विनाशेपि कार्यस्थिति रूप अर्थः विश्व शब्द तात्पर्यात् लभ्यते। तेन निमित्तस्य अपाय नैमित्तिकस्यापि अपायः इति फलितार्थः संगच्छते। निमित्तस्य विनाशे जातस्य कार्यस्यापि निवृत्तिः भवतीति कयटस्याशयः। शुत्थित शब्दात् अत इय इति सूत्रेण इयं प्रत्यय तत्र आद्यचः वृद्धौ सवर्ण दीर्घस्य निमित्तस्य अपाय जातस्य सवर्ण दीर्घस्य निमित्तकस्यापि नाम कार्यस्यापि अनया परिभाषया निवृत्तिः स्यात्। अतः साबुत्थिति रीति प्रयोगापत्तिवारणाय समर्थग्रहणं परिभाषा ज्ञापन अनन्तरं स्वांशे चरितार्थम्। एवं च पपुष इत्यादौ बलादित्वस्य निमित्तस्य वशो संप्रसारणम् इति संप्रसारणे विनाशे पपि उस अस इति स्थिते पूर्वं जातस्य नैमित्तिकस्य इतः निवृत्तिः अनया परिभाषया भवति। इतः पूर्वम् अस्माभिः प्रतिपादितं यत् इयं ज्ञापकसिद्धा परिभाषा। एवं च समर्थानां प्रथमात्वा इति सूत्रे समर्थग्रहणम् अस्याः ज्ञापकम् इति। परन्तु कयटेन यत् व्याख्यातं तत्र अनुमीयते यत् अस्याः परिभाषायाः लोकन्यायसिद्धत्वम् अपि अस्ति। यद्यपि कयटेन लिखितेन च अकृतव्यूह परिभाषायाः ज्ञापकसिद्धत्वं प्रतिपादितं, तथापि कयटमतस्य लौकिकन्यायसिद्धत्वम् अपि वर्तते। लोके द्विविधं निमित्तं दृश्यते। एकं भवति कार्यस्थितिनियामकं, द्वितीयं निमित्तं भवति कार्यस्थिति अनियामकम्। यस्य स्थितिपर्यन्तमेव कार्यं तिष्ठति तन्निमित्तकं तत्कार्यस्थितिनियामकम् उच्यते। कार्यस्थितिनियामकनिमित्तं यावत् तिष्ठति तावत् एव कार्यं तिष्ठति इति अर्थः। यथा यावत् पर्यन्तं तन्तुसंयोगः कारणं तिष्ठति तावत् पर्यन्तम् एव घटः तिष्ठति। तन्तुसंयोगः कार्यस्थितिनियामकं निमित्तं स्वीक्रियते। न्यायशास्त्रे अपेक्षाबुद्धिः वर्तते। अपेक्षाबुद्धिः किम्? अयमेकः इत्याकारिका अपेक्षाबुद्धिः। स्वस्थितिकालपर्यन्तं
दित्वबुद्धि कार्य स्थितेः संपादिका भवति। अपेक्षा बुद्धिनाशे दित्वादि बुद्धेः नाशो भवति। अतः न्यायमुक्तावल्यां प्रोक्तम् अपेक्षा बुद्धि नाशात् च नाशः तेषां निरूपितः। एवमेव प्रारब्धाख्यं कर्म संसार स्थिति नियामकम् तस्य प्रारब्ध कर्म क्षये संसार स्थितिरपि निवर्तते इति वेदांत शास्त्रे प्रतिपादितम्। तस्य उपयोगेन विनाशे जाते तज्जन्यः संसारोऽपि नश्यति। अर्थात तस्य प्रारब्ध कर्म क्षये संसार स्थितिरपि निवर्तते इति शास्त्रकाराः वदन्ति। अतएव नाभुक्तं क्षीयते कर्म क्षीयन्ते चस्य कर्माणि तस्मिन् दृष्टे परावरे इति द्वयोः वचनयोः परस्परं न विरोधः। नाभुक्तं क्षीयते इति यत् वचनं तत्तु प्रारब्ध कर्म संबंधी। भोगमंतरा प्रारब्ध कर्मणः निवृत्तिः न भवति। क्षीयन्ते चस्य इति वचनं संचित कर्म संबंधी। संचित कर्मणः भगवत दर्शनादिना निवृत्तिः भवति। द्वितीयं निमित्तं तद अनियामकं निमित्तं यस्य विनाशेपि कार्यस्थितिः दृश्यते। यथा तंतुवाय तंतुवायस्य दिवंगतेपि तस्मिन् दिवंगतेपि तेन निर्मितस्य पटस्य स्थितिः दृश्यते, तस्य विनाशः नैव भवति। एवंच दंडादेः घटस्थिति नियामकत्वं नास्ति। दंडादेः असत्त्वेपि घटादि स्थिति दर्शनात् दंडनाशे घटनाशस्य दर्शनं न कुत्रापि भवति। यत्र शास्त्रे लोके च द्विधा अपि दृष्टान्ताः दृश्यन्ते। व्याकरणशास्त्रे तु लक्ष्यानुसारात् व्यवस्था विधेया। अपेक्षा बुद्धिनाशेन जातदित्वादि बुद्धिनाशः इव प्रारब्ध कर्म क्षयात् संसारस्य निवृत्ति कल्पनम् इव निमित्तस्य विनाशे घटादि स्थितिरिव निमित्त विनाशेपि कार्यस्थितिः कार्यं न निवर्तते इति कयटस्याशयः। अकृत विभावा पाणिनीयाः इति परिभाषा विषये नागेशस्य किं मतम् अस्ति इति विचार्यते। नागेशः भाष्ये अस्याः परिभाषायाः दर्शनाभावं प्रमाणीकृत्य एनां परिभाषां न स्वीकरोति। अर्थात भाष्ये न कुत्रापि यं परिभाषा विचारिता न उल्लिखिता। परिभाषायाः प्रयोजनम् अन्यथा संसाधितं नागेशेन। परिभाषायाः यत् फलं दीक्षितेन प्रतिपादितं कयटेनापि प्रतिपादितं सेदुष इति रूपसिद्धि इति तस्य
रूपस्य सिद्धिः नागेशेन अन्यथा कृता। नागेशमते सेदुष इत्यत्र पदावधिक अन्वाख्यानं करिष्यते। पदावधिः यस्मिन् तद अन्वाख्यानं सिद्धि प्रकारः इति पदावधिकम् अन्वाख्यानं पद परिसमाप्ति पर्यन्तं प्रकृति प्रत्ययान् संस्थाप्य साधनं कर्तव्यम्। अत्र पक्षे तत्र सिद्धान्तः भवति। सिद्धातुः लिट् लकारे लिटस्थाने क्वसु प्रत्यये प्रातिपदिकत्वे द्वितीया विभक्तौ बहुवचने सस् प्रत्यये द्वित्वे अभ्यासत्वे अभ्यासस्य अतः एत्वे अभ्यासस्य लोपे सेद् वस् अस् इति स्थिते। वशोः संप्रसारणम् इति सूत्रेण संप्रसारणस्य वस्वेकाचाद् घषाम् इति सूत्रेण इडागमस्य च उभयोः प्रतिपद विधित्वेपि इडागमः अनित्यः। संप्रसारणं नित्यम् इडागमे कृतेपि अकृतेपि संप्रसारणं प्राप्नोति। कृताकृत प्रसंगित्वात् नित्यतया पूर्वं संप्रसारणं भवति। ततः बलादित्वाभावात् इडागमस्य प्राप्तिरेव नास्ति। अतः अकृतव्यूहा परिभाषायाः किमपि प्रयोजनं नास्ति इति नागेशेन प्रतिपादितम्। इत्थम् अकृतव्यूहाः पाणिनीयाः इति परिभाषा विषये व्याख्यानं सम्पन्नम्। अधुना तत्र निष्कर्षः उपस्थाप्यते। अकृतव्यूहाः पाणिनीयाः इति ज्ञापकसिद्धा परिभाषा। समर्थानां प्रथमाद्वा इति सूत्रस्थं समर्थानाम् इति पदग्रहणम् अस्याः परिभाषायाः ज्ञापकत्वम्। कयटमते अस्याः न्यायमूलकत्वम् अपि अस्ति। कयटेन दीक्षितेन च यं परिभाषा स्वीकृता नागेशेन परिभाषेयं नाङ्गीकृता। परिभाषायाः अर्थविषये कयट दीक्षितयोः मतभेदो अस्ति। दीक्षितमते निमित्त विनाशोन्मुखं दृष्ट्वा तत्प्रयुक्तं कार्यं न कुर्वन्ति पाणिनीयाः इति परिभाषार्थः। कयटमते तु निमित्तापाये नैमित्तिकस्यापि अपायः इति न्यायेन निमित्तं विनाशोन्मुखं दृष्ट्वा तत्प्रयुक्तं कार्यं न भवति। विशिष्टः ऊहः व्यूहः। ऊह नाम तर्कः, निश्चयः, शास्त्र प्रवृत्ति विषयः। पदावधिकम् अन्वाख्यानं स्वीकृत्य सेदुष इति रूपं संसाध्य परिभाषा प्रत्याख्याता नागेशेन। अधुना व्याख्यानं समाप्तम्।